वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां स्वागतं सुस्वागतं च व्याहरामि। अहं प्रोफेसर किशोरचंद्र पाठी। अधुना लघुशब्देन्दुशेखर ग्रन्थस्य कारक प्रकरणं समाश्रित्य विचारः करिष्यते। आदौ अनभिहिते इति सूत्र विषये चर्चा करिष्यते। अस्य सूत्रस्य मुख्यांशः पाठस्य वर्तते। कर्मणि द्वितीया इत्यादि सूत्राणां नियमत्वं, कारकं विभक्त्यर्थः, संख्या विभक्त्यर्थः, द्योतक विषये उक्तार्थानाम् इति न्यायस्य प्रवृत्तिः, धातुरपि पंचकम् अर्थः। अनभिहिते इति अधिकार सूत्रं वर्तते। उत्तरोत्तर अस्य सूत्रस्य गमनं भवति। अतएव उत्तरत्र संबध्यते इदम् अधिकार सूत्रम्। विधि सूत्र एकवाक्यतया बोधजनकत्वम् अधिकारत्वम् अथवा स्वदेशे वाक्यार्थ बोध उत्तरोत्तर सूत्रेषु स्वघटक पद संपर्कम् अधिकार सूत्रम्। अभिपूर्वकात् धा धातोः अक्त प्रत्यय दधातरि इति सूत्रेण धा इत्यस्य स्थाने हि आदेशे अभिहितम् इति पदं निष्पन्नं भवति। अस्य सूत्रस्य अधिकारः द्वितीयाध्यायस्य तृतीयपादस्य समाप्तिपर्यन्तं वर्तते। अस्य प्रभावः कारक विभक्तौ वर्तते, किन्तु उपपद विभक्तौ अस्य सूत्रस्य प्रवृत्तिः न भवति। अत्र अभिहित शब्दः उक्तार्थकः, अनभिहितः अनुक्तः। अभिधानम् अर्थस्य प्राधान्येन कथनम्। यस्मिन् अर्थे प्रत्ययः सः उक्तः, अर्थात् यत्र वाक्ये क्रियायाः कर्तरि कर्मणि चार्थे प्रत्ययो विहितः तत्र कर्ता कर्म च उक्तं भवति। तत्र एकस्य उक्तत्वे अन्येषां सर्वेषाम् अनुक्तत्वं भवति। अधुना सूत्रार्थः विविच्यते। एकपदात्मकम् इदं सूत्रम्। अनभिहिते इति सप्तम्यन्तं पदम्। न अभिहितः अनभिहितः तस्मिन् अनभिहिते। अत्र नय तत्पुरुष समासः। अभिहित शब्दः उक्तार्थकः, अनभिहिते अनुक्ते इत्यर्थः। इदं सूत्रं कर्मणि द्वितीया इत्यादिषु सूत्रेषु उपतिष्ठते। तेन अभिहिते कारके कर्मादि संज्ञा, अनभिहिते कर्मणि द्वितीया, अनुक्ते कर्तरि तृतीया, अनुक्ते करणे तृतीया, अनुक्ते संप्रदाने चतुर्थी, अनुक्ते अपादाने पंचमी, अनुक्ते अधिकरणे सप्तमी। एवं प्रकारेण एवं रीत्या सर्वत्र योजना करणीया। अभिहिते तु सर्वत्र प्रथमा एव। उक्ते कर्तरि प्रथमा, उक्ते कर्मणि प्रथमा, उक्ते करणे प्रथमा, उक्ते संप्रदाने प्रथमा, उक्ते अपादाने प्रथमा, उक्ते अधिकरणे च प्रथमा भवति। कर्मणि द्वितीया इत्यादि सूत्राणां नियमत्वं प्रतिपाद्यते। जातिः, व्यक्तिः, लिंगम, संख्या, कारकं च
इति पंचकं प्रातिपदिकार्थः इतः पूर्वम् अस्माभिः विचारितः। पंचकं प्रातिपदिकार्थ पक्षे प्रातिपदिकेन एव संख्या कारकयोः ग्रहणं भवति। अनिर्दिष्टाः प्रत्ययाः स्वार्थे भवन्ति इति न्यायेन सुऔजसमौत्षष्टाभ्यां भिस् इत्यादि सूत्रेण अमादि प्रत्ययानां विधानं संभवति। अतः कर्मणि द्वितीया द्वयोकयो द्विवचनैकवचने बहुषु बहुवचनम् इत्यादि सूत्राणां वैर्थ्यं स्यात्। व्यर्थं सत् नियमयति यत् एकत्व विशिष्टे कर्मणि द्वितीयैव, एकत्व विशिष्टे कर्तरि तृतीया एव, द्वित्वे विशिष्टे कर्मणि द्वितीया द्विवचने जने एवं प्रकारेण, अथवा कर्मगते एकत्वे द्वितीया एव इति बोधः भवति। अर्थात एतादृशः अर्थ नियमः अस्माभिः कृतः। प्रत्यय नियम पक्षे तु नियमाकारः एवं भवति यत् एकत्व विशिष्टे कर्मणि एव द्वितीया, अथवा कर्मत्वगते एकत्वे एव द्वितीया। भवन्तः जानन्ति नियमः द्विविधः, प्रत्यय नियमः, अर्थ नियमः। प्रत्यय नियम पक्षे नियमाकारः भिन्नः, अर्थ नियम पक्षे नियमाकारः भिन्नः भवति। इत्थं कर्मणि द्वितीया द्वयोकयो द्विवचनैकवचने इत्यादि सूत्राणां नियमत्वं सिद्धं भवति। कारकं विभक्त्यर्थः इति पक्षे अनभिहित अधिकारः व्यर्थः इत्यस्मिन् विषये चर्चा करिष्यते। अत्र पक्षद्वयं भवति। कारकं विभक्त्यर्थः इति एकः पक्षः, संख्या विभक्त्यर्थः इति अपरः पक्षः। तत्र कारकं विभक्त्यर्थः इति पक्षे कारकस्य प्राधान्यं, संख्या विभक्त्यर्थः इति पक्षे संख्यायाः प्राधान्यं। तत्र आदौ कारकं विभक्त्यर्थः इति पक्षं समाश्रित्य विचारः उपस्थाप्यते। कर्मणि द्वितीया द्वयोकयो द्विवचनैकवचने इति द्वयोः सूत्रयोः एकवाक्यता भवति। एकस्मिन् कर्मणि द्वितीयैकवचनम् इति वाक्यार्थबोधः भवति। अत्र पक्षे कर्मादि अर्थस्य प्राधान्यम् अस्ति, यतः एकत्व संख्यायाः प्रकारतया विशेषणतया अप्रधानतया वा बोधो भवति। कारकस्य प्राधान्यात् कारकं विभक्त्यर्थः इति अयं पक्षः। कारकं विभक्त्यर्थः इति पक्षे अनविहिताधिकारः व्यर्थः। अत्र प्रत्ययद्वारा कर्मार्थः उक्तो भवति, अतः उक्तार्थानाम् अप्रयोगः इति न्यायेन उक्तकर्मार्थे पुनः द्वितीया विभक्तेः प्राप्तिरेव नास्ति। यथा बहुपटुः इत्यत्र बहुच प्रत्ययेन उक्तत्वात् यथा कल्पप्रत्ययो न भवति, तथैव क्रियते कटः इत्यादौ तिङ्गादिभिः उक्तत्वात् द्वितीया न भविष्यति। अतः सूत्रजबोध विषय प्रधान विषयेण उक्तार्थानाम् इति न्यायेन सिद्धेः इति लघुशब्देन्दुशेखरे नागेशेन प्रतिपादितम्। अर्थात कर्मणि द्वितीया इति सूत्रजन्यः एकस्मिन् कर्मणि द्वितीयैकवचनम् इत्याकारकबोधः तस्य कर्मार्थ प्रधान प्रधान कर्मार्थस्य उक्तत्वात् उक्तार्थानाम् अप्रयोगः इति न्यायेन पुनः द्वितीया विभक्तिः नैव भविष्यति। भाष्यकारेणापि कारकं विभक्त्यर्थः
इति पक्षं स्वीकृत्य अनभिहिते इति सूत्रं प्रत्याख्यातम्। उक्तार्थानाम् इति न्यायस्य व्यभिचारो वर्तते। उक्तार्थानाम् अप्रयोगः इति न्यायं समाश्रित्य अनभिहिते अधिकारस्य प्रत्याख्यानं कृतम्। किन्तु अस्य न्यायस्य कुत्रचित् व्यभिचारो दृश्यते। यथा द्वौ ब्राह्मणौ इत्यत्र द्विशब्दः ब्राह्मण शब्दश्च वाचकः, औ प्रत्ययः द्योतकः। द्वौ इत्यत्र द्विप्रातिपदिकस्य वाच्यार्थः द्वित्वम् औ विभक्तिः अनुवादिका भवति। यतः औ प्रत्ययं विनापि द्विप्रातिपदिकात् द्वित्वार्थः प्रतीयते। एवं च ब्राह्मणौ इति उक्तौ द्वित्वरूपस्य अर्थस्य प्रतीतौ तदर्थं द्वौ इति प्रयोगस्य प्रयोजनं नास्ति। परन्तु अत्र उक्तार्थानाम् अप्रयोगः इति न्यायस्य प्रवृत्तिर्न भवति। अतः अस्य न्यायस्य व्यभिचारो दृश्यते। यदि उक्तार्थानाम् इति न्यायस्य व्यभिचारो अस्ति तर्हि तन्न्यायम् आश्रित्य कथम् अनभिहितेन इति अधिकारः प्रत्याख्यातः इति शंका आगच्छति। अत्र समाधानम् उपस्थाप्यते। वस्तुतः दीर्घधं सुबधं भवति इति न्यायेन द्वौ ब्राह्मणौ व्यतिलुनिते इत्यादि प्रयोगाः विहिताः। एवं च अत्र द्योतकवाचकयोः समुचयो दृष्टः। दीर्घधं सुबधं भवति इति न्यायः वर्तते। यथा वाच्यवाचकयोः द्योतकयोः मध्ये प्रयुक्तो भवति, तथैव द्योतकयोः मध्ये प्रवृत्ति भवति। अतः व्यतिलुनिते इत्यत्र कर्म व्यतिहारे अर्थे व्यति उपसर्गो द्योतकः एवं ते प्रत्ययोपि द्योतकः। परन्तु लाघवात् लक्ष्यानुरोधात् च उक्तार्थानाम् अप्रयोगः इति न्यायः अनुसरणीयः। अस्य न्यायस्य अंगीकारे अनभिहिताधिकारस्य आवश्यकता नास्ति। अतः लाघवं भवति इति नागेशस्य आशयः। संख्या विभक्त्यर्थः इति पक्षे तु अनभिहिताधिकारः आवश्यकः। कथम् इति चेत् संख्या विभक्त्यर्थ इति पक्षे कर्मणि यत् एकत्वं तत्र द्वितीयैकवचनम् इति अर्थः स्यात्। अत्र संख्या विशेषकबोधो भवति, कर्मार्थः विशेषणतया उक्तो भवति। एवं च कृतः कटः इत्यादौ अक्तप्रत्ययेन कर्ममात्र उक्तावपि तद एकत्वस्य अनुक्तत्वात् अम् विभक्तिः प्राप्नोति। अतः द्वितीया विभक्ति वारणाय अनभिहिताधिकारः कर्तव्यः। अत्र कर्मणि द्वितीया इति सूत्रात् प्रातिपदिकार्थ सूत्रस्य परत्वात् प्रथमा स्यात् इत्यपि वक्तुं न शक्यते। यतः ततोपि कर्तृकर्मणः कृति इति सूत्रस्य परत्वात् कृज्योगलक्षणा षष्ठी प्राप्नोति। अतः संख्या विभक्त्यर्थ पक्षे अनभिहिते इति सूत्रं करणीयम्। कर्मादिषु विभक्त्यर्थत्व व्यवहारः भाष्यसम्मतः इति शंका। सुपां कर्मादयोपि अर्थाः संख्या चैव तथा तिंगाम इत्यत्र विभक्त्यर्थत्व व्यवहारो भाष्यकृता कृतः
पंचकं प्रातिपदिकार्थः इति पक्षे कर्मादिषु विभक्त्यर्थत्व व्यवहारस्य भाष्य सम्मतस्य का गतिः स्यात् इति शंका उदेति। 14 अधुना समाधानं वस्तुतः कर्मादिषु विभक्त्यर्थत्व व्यवहारः भाष्यकृताकृतः तस्य कर्मादीनां विभक्तिवाच्यत्वे न तात्पर्यम् कर्मादीनां द्वितीयत्वमेव एवं च प्रकृतस्थले अनिर्दिष्टाः प्रत्ययाः स्वार्थे भवन्ति इति न्यायस्य विषयता न स्यात्। तथा च कर्मणि द्वितीया द्वयोकयोर्द्विवचनैकवचने इत्यादीनां सूत्राणां नियमार्थता नोपपद्यते। बहुषु बहुवचनम् इति सूत्रे भाष्ये एतत् समुपपादितम्। द्योतक विषये उक्तार्थानाम् इति न्यायस्य प्रवृत्तिर्भवति इत्यस्मिन् विषये चर्चा क्रियते। द्योतक विषयेपि उक्तार्थानाम् अप्रयोगः इति न्यायः प्रवर्तते इति अधिपरि अनर्थकौ इति सूत्रे भाष्ये स्पष्टम्। तत्र भाष्ये अध्यागच्छति इति प्रयोगे आङ् उपसर्गः आगमनार्थस्य द्योतकः एवं अपि उपसर्गोपि आगमनार्थस्य द्योतकः। अत्र अधिपरि इति उपसर्गद्वयं योजितं सूत्रे अध्यागच्छति इत्यत्र किं भवति? अधि उपसर्गः वर्तते, आङ् उपसर्गः वर्तते। अत्र एकस्य उपसर्गस्य प्रयोगः करणीयः, अपरस्य उपसर्गस्य आवश्यकता नास्ति इति भाष्यस्य तात्पर्यम्। अत्र उक्तार्थानाम् अप्रयोगः इति न्यायेन अपि उपसर्गस्य वा अधि उपसर्गस्य प्रयोगः न स्यात् इति भाष्ये आशंकितम्। अध्यागच्छति इत्यत्र केवलम् आङ् उपसर्गस्य प्रयोगः करणीयः अथवा अधि उपसर्गस्य प्रयोगः करणीयः। एवं च अपुपौ द्वौ इत्यादौ उक्तार्थानां प्रयोगदर्शनेन समाहितम्। अनेन भाष्येण द्योतको विषयेपि उक्तार्थानाम् इति न्यायस्य प्रवृत्तिर्भवति इति प्रतीयते। द्विदशाः इत्यादौ उक्तार्थानाम् इति न्यायस्यापि प्रवृत्तिर्भवति। द्वि आवृता दश द्विदशाः इति बहुव्रीहि समासः भवति। द्विदशाः नाम विंशतिः। संख्यया व्यया सन्ना दूराधिक संख्याः संख्ये इति सूत्रेण समासो विधीयते। सच समासः बहुव्रीहि। अत्र सुजर्थे बहुव्रीहि समासः विधीयते। अत्र द्विदशाः शब्दात् संख्यायाः क्रियावृत्ति गणनार्थे द्वि त्रि चतुर्भ्यो शुच् इति सूत्रेण शुच् प्रत्ययो भवति। अभ्यावृत्ति अर्थे अभ्यावृत्ति नाम जन्म, क्रिया जन्म गणना वृत्तेः संख्यावाचकात् शब्दात् स्वार्थे शुच् प्रत्ययो विधीयते। अत्र द्विदश इत्यत्र संख्यायाः अभ्यावृत्तिः भवति। अतएव
अत्र शुच् प्रत्ययः प्राप्नोति, परंतु अत्र समास विधान अनंतरम पुनः शुच् प्रत्ययो न भवति। यतः वृत्तौ नाम समासे तु शुचर्थान्तस्य अंतर्भावेन शुच् प्रत्ययस्य यः अर्थः अव्यावृत्ति रूप अर्थः क्रियाजन्म रूप अर्थः सः अर्थः समासे अंतर्भावः भवति। अतएव एकार्थी भाव आश्रयणात् उक्तार्थानाम प्रयोगः इति न्यायेन शुच् प्रत्ययस्य पुनः प्रयोगः न स्यात्। एवं च शुच् प्रत्ययस्य यः अर्थः सः अर्थः समासेन उक्तः। माशशः इत्यादौ अपि उक्तार्थानाम् इति न्यायस्य प्रवृत्तिः भवति। माशं माशं ददाति इति विग्रहे संख्यैकवचनाच्च विप्सायाम् इति सूत्रेण सस्प्रत्यये माशशः इति रूपं निष्पन्नम्। पुनः नित्य विप्सयोः इति सूत्रेण विप्सायां द्विवचनं प्राप्नोति। अत्र सस्प्रत्यय द्विवचनयोः द्वयोरपि विप्सार्थ द्योत्य, अतः तद्धित प्रत्ययेन अर्थात शस् प्रत्ययेन विप्सार्थस्य उक्तत्वात् उक्तार्थानाम् अप्रयोगः इति न्यायेन विप्सायां पुनरपि द्विवचनं न भवति। एतत् सर्वं सर्वस्व द्वे इति सूत्रे भाष्ये आलोचितम्। उक्तार्थानाम् अप्रयोगः इति न्यायं समाश्रित्य माशशः इत्यत्र विप्सार्थे द्विवचनं नैव जातम्। एवं च उक्तार्थानाम् अप्रयोगः इति न्यायः अन्यत्र यथा माशशः इत्यत्र द्विदशः इत्यत्र अभ्यागच्छति इत्यत्र अस्य न्यायस्य प्रवृत्तिः भवति, तथैव प्रकृतसूत्रेपि उक्तार्थानाम् अप्रयोगः इति न्यायं समाश्रित्य अनभिहित अधिकारः प्रत्याख्यातः नागेशेन। तत्र धातोरपि पंचकम् अर्थः। यथा जातिः व्यक्तिः लिंगम संख्या कारकं च इति पंचकं प्रातिपदिकार्थः अस्माभिः स्वीकृतः, तथैव क्रियात्वं क्रिया कालः कारकं संख्या च इति पंचकं धात्वर्थः। अनिर्दिष्टाः प्रत्ययाः स्वार्थे भवन्ति इति नियमेन टिप्तस्झि इत्यादि सूत्रेण एकत्व विशिष्ट कर्मत्वादि अर्थे आत्मने पद प्रत्ययस्य ते इत्यस्य विधानं संभवति। एवं च द्वयोकयोदिवचनैकवचने भावकर्मणोः इत्यादि सूत्राणां नियमत्वं स्यात्। एकत्व विशिष्टे कर्मणि एव तं इति नियमार्थक प्रतिपादिका भाष्योक्ति अत्रार्थे संगच्छते। अर्थात पंचकं धात्वर्थ पक्षे भाष्यकारस्य सम्मतिः वर्तते। एवं च द्वयोकयो द्विवचनैकवचने भावकर्मणोः इत्यादि सूत्राणां नियमत्व पक्षेपि भाष्यकारस्य सम्मतिः वर्तते। कर्मणि आत्मनपद प्रयोगे लभते इति प्रयोगस्य कथम उपपत्तिः
इति विवेच्यते। एकत्व विशिष्टे कर्मणि एव तंग इति नित्यो यत् समव्यवहारे एव प्रवर्तते सब विकरणे नियमोऽयं न प्रवर्तते। अतः लभते इत्यादि प्रयोगस्य उपपत्तिः भवति। पंचकं धात्वर्थः इति नागेशेन उपस्थापितः। अत्र किं प्रमाणम् अस्ति एतद् विषये चर्चा क्रियते अधुना। पंचकं धात्वर्थ इति स्वीकारे कारकस्य संख्यायाश्च धात्वर्थ सिद्ध्यति। अतएव दधि अजर्घाः अवेत इत्यादौ प्रातिपदिक धातुभ्याम एव बोध भवति। अत्र प्रत्ययस्य श्रवणं नास्ति। अस्य अयं भावो यत् दधियानय इति उक्ते अत्र वाक्ये दधीति कर्मवाचकं पदं द्वितीया विभक्ति वर्तते, परंतु अत्र अम्प्रत्ययो नास्ति। दधीति केवलं प्रातिपदिकं वर्तते, प्रत्ययस्य श्रवणं नास्ति। प्रत्ययः कुत्र गतः? न स्वमोर् नपुंसकात् इति सूत्रेण तस्य अं प्रत्ययस्य लुग् जातः। केवलं दधीति प्रकृति भागो अवशिष्यते। एवं च पंचकं प्रातिपदिकार्थ इति स्वीकारात् एव दधि इति प्रातिपदिकात् कर्मकारकस्यापि बोधः भवति। एवं च प्रत्ययस्य द्योतकत्वं सिद्ध्यति। एवं अपि अवेत् इत्यत्रापि धातु भागो वर्तते। प्रत्ययस्तु लुप्तः, केवलं धातुः एव अर्थस्य उपस्थितिः भवति। विदज्ञाने इति धातोः लङ् लकारे प्रथम पुरुषैकवचने अवेत् इति रूपं भवति। अत्र ति प्रत्ययस्य इकारः इतश्च इति सूत्रेण लुप्यते। एवं च अवशिष्टस्य त इत्यस्य हलङ्ग्याभ्यो दीर्घात् सूति सी अपृक्तं हल् इति सूत्रेण तकारस्य लोपो भवति। अत्र समुदायः प्रत्ययः लुप्तः, केवलम् अवेत् इति धातुरेव अवशिष्यते। तस्मात् अवेत् इति धातु भागात् अर्थबोधः भवति। एवं च अजर्घाः इत्यादौ अपि अजर्घाः इति रूपं कथं सिद्ध्यति एतद् विषये आलोच्यते। गृधू अभिकाङ्क्षायाम् इति धातोः धातोरेकाच् इति यङ् प्रत्यय तस्य लुकि तस्य प्रत्ययलक्षणेन यङन्तत्वात् संयङ्गोः इति सूत्रेण द्वित्वे अभ्यासत्वे उरोतीति सूत्रेण अत्वे रपरत्वे जत्वे रुग्रिकौ च लुकि इति सूत्रेण अभ्यासस्य रुगागमे जगृध् इत्यस्य धातुत्वे लङ् लकारे सिप् प्रत्यये अडागमे सप् विकरणे अदादित्वात् तस्य सपः लुकि उत्तरखण्डे लघुपदः गुणे अजर्गध इति स्थिते सेः ईकारलोपे हलङ्ग्याभ्यो इति सकारस्य लोपे अजर्गध इति जाते एकाचो बसो भस झसन्तस्य सद्घोः
इति सूत्रेण भस्भावे झलां जसन्ते इति जस्त्वे दश्च इति दस्य ऋत्वे अनुबंध लोपे अजर्घरार इति स्थिते रोरि इति रेफलोपे ढ्रलोपे पूर्वस्य दीर्घोणः इति दीर्घे रेफस्य विसर्गे अजर्घः इति सिद्ध्यति। अत्र सिप् प्रत्ययः लुप्तः केवलं धात्वंशः अवशिष्टः। अजर्गाः इत्यस्मात् धातुभागात् अर्थबोधः भवति। अतः कारकस्य संख्यायाश्च धात्वर्थत्वं सिद्धम्। इत्थं पंचकं धात्वर्थ इति सिद्धान्तपक्षः। अतः भावे कर्मणि चार्थे वर्तमानात् धातुः आत्मनेपदं भवतीति भावकर्मणः इति सूत्रस्य अर्थः प्रदर्शितः भाष्ये। कारक संख्याभ्यां विभक्तिः द्युत्यते। अतः सुबन्तं तिङन्तं उभयत्रापि प्रत्ययार्थस्य विशेषणत्वं सिद्धम्। तिङन्तस्थले धात्वर्थ व्यापार मुख्य विशिष्य बोध भवति। यथा पचति इत्यादौ एककर्तृ विशिष्ट वर्तमाना पचिक्रिया इति रीत्या बोधः सुलभः। एवं प्रकारेण अनभिहिते इति सूत्रस्य व्याख्यानं समाप्तम्। अधुना पाठ्यांशः उपस्थाप्यते। अनभिहिते इति अधिकार सूत्रम्। अनभिहिते अनुक्ते इत्यर्थः। पंचकं प्रातिपदिकार्थ पक्षे कर्मणि द्वितीया द्वयोः कयोः इत्यादि सूत्राणां नियमत्वम्। कारकं विभक्त्यर्थ इति पक्षे अनभिहिते इति सूत्रं न करणीयम्। कारकं विभक्त्यर्थ इति पक्षं स्वीकृत्य सूत्रमिदं प्रत्याख्यातं भाष्यकृता। संख्या विभक्त्यर्थ इति पक्षे सूत्रमिदं आवश्यकम्। द्वौ ब्राह्मणौ व्यतिलुनिते इत्यादौ द्योतकवाचकयोः समुच्चयः दीर्घं सुबद्धम् इति न्यायेन दृष्टः। व्यतिलुनिति इत्यत्र बि उपसर्ग वर्तते, अपि उपसर्ग वर्तते, लुञ्छेदन इति परस्मैपदी धातुः वर्तते। तत्र कर्म व्यतिहार रूपे अर्थे आत्मनेपदं भवति। तदर्थं सूत्रम् अपि अस्ति। तर्हि यदि आत्मनेपदं कर्म व्यतिहार रूप अर्थं द्योतयति तर्हि व्यति उपसर्गस्य का आवश्यकता अस्ति इति दृष्ट्वा उक्तं दीर्घं सुबद्धम् इति न्यायेन तत्र समुच्चयः दृष्टः। कर्मादीनां द्योतकत्वं। द्योतक विषयेपि उक्तार्थानाम् अप्रयोगः इति न्यायः प्रवर्तते। अध्यागच्छति, माशशः, द्विदशा इत्यादयः प्रयोगाः अत्रार्थे प्रमाणम्। धातुरपि पंचकम् अर्थः। क्रियात्व, क्रिया, काल, कारक संख्या भेदेन पंचकम् धात्वर्थः इति सम्।